विद्यकेन योऽपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। योगदर्शने अस्माकं योगदर्शने आरम्भं कृतवन्तः वयं। यदा वृत्तिसारूप्यं भवति तदा चित्तस्य वृत्तिसारूप्यं भवति, द्रष्टा आत्मानं द्रष्टुं न शक्नोति, तस्य स्वरूपविषये ज्ञानं न भवति। यदा वृत्तीनां निरोधः भवति तदा द्रष्टुः स्वरूपे अवस्थानं भवति। वृत्तीनां विषये वयम् अभ्यासवैराग्यम् एतद् विषये, अनन्तरम् ईश्वरप्रणिधानानि, एतत् सर्वमपि वयं दृष्टवन्तः। अष्ट उपायाः, एते अष्ट उपायाः सूचिताः। तदनन्तरम् अस्माकं यदा चित्तस्य निर्मलता भवति तदा निरुद्धं चित्तं कथं भवति? तत्र निरुद्ध चित्ते अंजनता भवति। सूत्रकारः वदति ततस्थ तदंजनता समापत्तिः। यदा क्षीण वृत्तेरभिजातस्यैव मणिर्गृहीत्री ग्रहण ग्राह्येषु ततस्थ तदंजनता समापत्तिः। यदा अस्माकं चित्तं निरुद्धं भवति, निरुद्ध चित्ते ग्राह्यस्य अपि ग्रहणस्य, ग्रहणं नाम अस्माकम् इन्द्रियाणि, ग्रहीता नाम अस्माकं आत्मा, एवं त्रयाणाम् अपि तत्र अंजनता भवति निरुद्ध चित्ते। सा समापत्ति नाम समाधि भवति। समाधि भवति, तत्रापि चत्वारः स्तराः उक्ताः सन्ति। तत्र तु शब्दार्थ ज्ञान विकल्पैः संकीर्णा भवति, सा समापत्ति तु सविकल्पा समापत्ति। यदा स्थूल विषयेषु भवति तदा शब्दार्थ ज्ञान विकल्पैः संकीर्णा, तदा सा सवितर्का समापत्ति। यदा अर्थमात्र निर्भासा भवति तदा सा समापत्ति निर्वितर्का समापत्ति। तादृशमेव सूक्ष्म विषयेषु यदा सा समापत्ति भवति तदा सा समापत्ति निर्विचारा भवति। निर्विचारा भवति तस्मिन् समये निर्विचारस्य वैशारद्यं यदा भवति तदा निर्विचार वैशारद्ये अत्र यदा निर्विचारस्य विशारद्यं भवति तदा अस्माकं समापत्ति एतादृशी भवति। एवं उक्ता सविकल्पा निर्विकल्पा निर्विचार सविचारा निर्विचारा। अनन्तरम् आसीत् निर्विचार समाधे वैशारद्यं यदा भवति तदा अग्रिमा स्थिति उक्ता अस्ति, सा तु अस्ति अध्यात्म प्रसादः भवति। निर्विचार वैशारद्ये अध्यात्म प्रसादः। अध्यात्म प्रसादः यदा भवति तथा ऋतंभरा प्रज्ञा, अस्माकं प्रज्ञा अस्माकं बुद्धि ऋतं धारयति। अत्र शब्दद्वयं भवति, ऋतं सत्यं। सत्यं नाम सापेक्षं सत्यं यत् अस्ति, ऋतं पारमार्थिकं सत्यम् अस्ति, तादृशं ऋतं भवति। सापेक्ष सत्यं यथा वयं
उपविष्टा स्मः, परन्तु सापेक्षमेतत्, यतोहि पृथ्वी तु भ्रमणशीला अस्ति, गति तत्र अस्ति, तस्मात् वयम् उपविष्टा स्म, सापेक्षमस्ति एतत्। निरपेक्षं तु एतत् नास्ति, तस्मात् वयं तु सापेक्ष सत्ये एव सर्वं व्यवहारं कुर्मः। पारमार्थिकं सत्यं किमस्ति, तत् ज्ञानं ऋतंभरा प्रज्ञा माध्यमेन भवति। यदा ऋतंभरा प्रज्ञा भवति तदा तस्य वैशिष्ट्यमस्ति, विशेषार्थमस्ति। ऋतंभरा प्रज्ञा द्वारा विशेषार्थं कथमस्ति, तदवति श्रुतानुमान प्रज्ञाभ्याम अन्य विषया विशेषार्थत्वात्। एषा प्रज्ञा श्रुत अनुमान द्वारा यत् ज्ञानं भवति, श्रुतेन ज्ञानं भवति, अनुमानेन ज्ञानं भवति, प्रत्यक्षेण तु ज्ञानम् अस्ति एव, तत् ज्ञानं यत् अस्ति तत् अपि विशेषार्थं भवति। तो यत् वयं शृणुमः, श्रवण माध्यमेन अनुमानेन बुद्धिगम्य ये विषयाः सन्ति, ततो अपि विशेषार्थता ऋतंभरा प्रज्ञायाः भवति। तस्मात् उक्तं विशेषार्थत्वम् अस्ति ऋतंभरा प्रज्ञायाः। तेन विशेषार्थत्वेन कश्चित् विशिष्टः संस्कारः भवति, स संस्कारः तु अन्य संस्काराणां प्रतिबन्धं करोति। अन्य संस्काराः तेन बाधिताः भवन्ति, तदा अन्य संस्काराः उत्पन्नाः न भवन्ति, तेषां समाप्तिः भवति। अन्य संस्काराणां यदा प्रतिबन्धः भवति तदा एक एव संस्कारः ऋतंभरा प्रज्ञायाः विशेषार्थ संस्कारः अस्ति। तदा अनन्तरं तस्य संस्कारस्य अपि निरोधः करणीयः भवति। यदा तस्य संस्कारस्य निरोधः भवति तेन सर्वनिरोधः भवति। पूर्व संस्काराणां निरोधः कृतः ऋतंभरा प्रज्ञा संस्कारेण, ऋतंभरा प्रज्ञा संस्कारस्य अपि यदा निरोधः भवति तदा सर्वनिरोधः भवति। सर्वनिरोधेन तदा निर्वीजः समाधि भवति इति समाधिपादः एतावत्पर्यन्तं वदति। एतानि सूत्राणि निर्विचार वैशारद्य अध्यात्म प्रसादः ऋतंभरा प्रज्ञा श्रुतानुमान प्रज्ञाभ्याम अन्य विषया तज्जा संस्कारोऽन्य संस्कार प्रतिबंधी तस्यापि निरोधे सर्वनिरोधा निर्वीजः समाधि। समाधिपादः एतावत्पर्यन्तम् अस्ति। समाधि नाम अस्माकं योगः, योगः नाम समाधि। तस्मात् समाधि विषयकं विवरणं समाधिपादे भवति। चित्तस्य वृत्ति सारूप्यं भवति लोके। वृत्तीनां निरोध निमित्तम् उपायाः सन्ति 8। यदा वृत्तीनां निरोधः भवति तदा चित्तस्य निर्मलता भवति। तादृशे निर्मले चित्ते ग्रहणस्य अंजनता भवति। ग्रहणस्य नाम दृश्यस्य, संसारस्य, लोकस्य अंजनता भवति। द्वितीय स्तरे तत्रैव अंजनता भवति इन्द्रियाणां ग्रहणस्य। ग्रहण विषयाणां येषाम् उपकरणैः, येषां करणैः माध्यमैः वयं ग्रहणं कुर्मः, इन्द्रियैः मनसा वयं ग्रहणं कुर्मः ग्राह्यस्य, तस्य अंजनता भवति। एषा द्वितीया अंजनता। तृतीय तु द्रष्टुः अपि अंजनता भवति, ग्रहीतुः अपि अंजनता भवति। यः ग्रहीता अस्ति, आत्मा अस्ति, तस्य अपि अंजनता भवति। एवं नाम त्रयाणाम् अपि अंजनता भवति। अंजनता तस्य आभासः, तस्य काचित् छवि निर्मिता भवति निरुद्धे चित्ते, तदा निर्मले चित्ते। तस्य नाम एव समापत्तिः अस्ति, नाम तस्य नाम एव समाधिः अस्ति। सा तु समाधि चतुर्विधा उक्ता। यदा स्थूल विषयेषु अस्ति तदा तु सवितर्का। सवितर्का अपि द्विविधा। यदा शब्द अर्थ ज्ञानेन संकीर्णा अस्ति तदा सवितर्का। यदा केवल अर्थमात्र निर्भासा अस्ति
तदा तु निर्वितर्का स्थूल विषयाणां सा एव समाधि यदा वयं सूक्ष्म विषयेषु समाधिं कुर्मः विचार स्तरे गच्छामः तन्मात्राणां विषये इंद्रियाणां विषये तदा तु सा सविचारा अस्ति यदा तत्र अपि त्रिविध संकीर्णता अस्ति तर्हि सविचारा यदा सा इतोपि अर्थमात्र निर्भासा तत्र भवति तदा निर्विचारा भवति एतः तु चतस्रः समाधयः उक्ताः सन्ति परन्तु एतासां सामूहिकं नाम अस्ति सवीजः समाधि सवीजा तत्र आलम्बनम् अस्ति तस्मात् सवीजाः सन्ति यदा निर्विचार समाधि अस्माकं इतोपि विशदा भवति इतोपि प्रखरा भवति तस्य वैशारद्यं भवति तदा अध्यात्म प्रसादः भवति तेन ऋतंभरा प्रज्ञा उत्पन्ना भवति तत्र विशेषा संस्कारा भवन्ति ते संस्कारा अन्य संस्काराणां प्रतिबन्धनं कुर्वन्ति अनन्तरं तेषामपि यदा प्रतिबन्धः भवति तदा निर्वीजा समाधि भवति एतावत्पर्यन्तं वयं समाधिपादं दृष्टवन्तः अनन्तरं द्वितीयपादः भवति साधनपादः तदा साधनानि सन्ति इदानीं पर्यन्तं यत् यत् प्रसङ्गवशात् आगतमस्ति समाधिपादे तत् सर्वम् उक्तं परन्तु द्वितीयपादे साधन विषये उक्तमस्ति तत्र आरम्भः अस्ति तपः स्वाध्यायेश्वर प्रणिधानानि क्रियायोगः एतेषां सामूहिकं नाम क्रियायोगः कस्य कस्य तपसः स्वाध्यायस्य ईश्वर प्रणिधानस्य च एवं एतेषां नाम क्रियायोगः तपः अस्माकं शारीरिकं मानसिकं वाचिकम् एतत् सर्वं तपः यथा द्वन्द्व सहनस्य या अस्माकं क्षमता अस्ति तस्य नाम तपः सर्वविध द्वन्द्व सहनस्य शारीरिकं भवतु वा मानसिकं भवतु वा वाचिकं भवतु वा एतत् सर्वं तपः तपः श्रेण्यां स्वाध्याय अस्ति स्वयमेव अध्ययनं स्वाध्याय स्वस्य विषयकम् अध्ययनं स्वाध्याय एवं सद्ग्रन्थानां स्वाध्यायः ईश्वर विषयकं चिन्तनं लोकस्य विषये अपि चिन्तनं स्वाध्यायः ईश्वर प्रणिधानं भगवतः शरणागति एतत् ईश्वर प्रणिधानम् एतस्य नाम क्रियायोगः क्रियायोगः अस्ति क्रियायोगेन किं भवति किमर्थं क्रियायोगः तस्य फलं किम् अस्ति तदवति समाधि भावनार्थः क्लेश तनुकरणार्थश्च क्रियायोगेन द्विविधं फलं भवति समाधि भावना भवति क्लेशानां तनुकरणं भवति तनुकरणं क्षीणकरणं भवति क्लेशा क्षीणा भवन्ति सूक्ष्मा भवन्ति एवं एतस्य प्रयोजनद्वयमुक्तमस्ति क्रियायोगस्य अनन्तरं क्लेशः समाधि विषये वयं पूर्वपादे पठितवन्तः अभ्यसितवन्तः इदानीं क्लेशः के सन्ति तदवति अविद्या स्मिता रागद्वेषाभिनिवेशाः क्लेशाः एते क्लेशाः सन्ति पञ्च अविद्या अस्मिता रागः द्वेषः अभिनिवेशः एते क्लेशाः क्लेशाः सन्ति एतेषाम् अपि उक्तमस्ति अविद्या क्षेत्रम् उत्तरेषाम् उत्तरवर्तीनां क्लेशानां क्षेत्रम् अविद्या अस्ति यथा कृषि क्षेत्रं भवति यत्र कृषि क्षेत्रम् अस्ति तत्रैव बीजानि उक्तानि वर्धन्ते तेषां सस्यरूपेण तेषां वृद्धिः भवति तथैव अविद्या क्षेत्रम् अस्ति तत्र यदि अन्य क्लेशानां यदि बीजाः भवन्ति पतन्ति तदा ते क्लेशाः वृद्धिं प्राप्नुवन्ति तथा वदति अविद्या क्षेत्रम् उत्तरेषां कीदृशानाम् उत्तरेषां तत्र प्रसुप्त तनु विच्छिन्न उदाराणां क्लेशाः कीदृशाः सन्ति प्रसुप्ताः सन्ति एते क्लेशाः सर्वदा अस्माकं चित्ते तिष्ठन्ति परन्तु सर्वदा दृष्टिगोचराः न भवन्ति तदा प्रसुप्ताः सन्ति ते सुप्तरूपेण तिष्ठन्ति तनु यदा वयं
क्रियायोगस्य आचरणं कुर्मः, अन्य साधनानां वयम् आचरणं कुर्मः, तदा एतेषां तनुकरणं भवति, एते क्षीणा भवन्ति। विच्छिन्नाः उदाराः च, उदारः क्लेशः यदा यस्य क्लेशस्य अभिभवा जाता अस्ति, प्रकटीकरणम् अस्ति, तर्हि सः क्लेशः तु उदारः अस्ति। तस्य उदारता समये अन्य क्लेशः किंचित तत्र अभिभूतः जाता अस्ति, सः तु विच्छिन्नः क्लेशः। यथा कदाचित् राग क्लेशः अस्माकं यदि उदारः अस्ति, तस्मिन् समये द्वेष क्लेशः सूक्ष्म अवस्थायां तिष्ठति, सः अभिभूतः भवति, तस्य दर्शनं तावत् न भवति, सः तु विच्छिन्नः। एवं वदति प्रसुप्ताः सन्ति एते क्लेशाः तनु भवन्ति यदा क्रियायोगस्य अन्यविध योग साधनानाम् आचरणं कुर्मः। उदाराः भवन्ति स्व यदा ते आनुकूल्यं प्राप्नुवन्ति, तादृशं वातावरणं प्राप्नुवन्ति, तदा उदारा भवन्ति, तस्मिन् समये अन्य क्लेशः विच्छिन्नः भवति। एवं प्रसुप्ततनु विच्छिन्नोदाराणाम्। अविद्या यत् अन्येषां क्षेत्रम् उक्तम् अस्ति, तस्य विषये उक्तम् अस्ति अनित्या शुचि दुःखानात्मसु नित्या शुचि सुखात्म ख्यातिरविद्या। अनित्य पदार्थे नित्यतायाः या भावना अस्ति, एकम् अनित्यमस्ति, सर्वदा एषः संसारः न स्थास्यति, परन्तु वयं चिन्तयामः अस्माकं सर्वदा आभासः भवति, एषः संसारः तु सर्वदा भविष्यति। यथा अस्माकं शरीरम् अस्ति, अनित्यमस्ति, परन्तु अस्माकं तस्य विषये नित्यता बोधः भवति। अस्माकं वर्तमानकालिक यः सम्बन्धः अस्ति सः सर्वदा भविष्यति, अस्माकं सम्बन्धिनः सर्वदा भविष्यन्ति, एते तेषां विषये अपि नित्यतायाः वयं भावं कुर्मः। तो अविद्या अस्ति एषा। अशुचि, यत् अशुचि अस्ति, अस्माकं शरीरम् अस्ति अपवित्रम् अस्ति, प्रतिदिनम् अस्माभिः स्नानमेव करणीयमेव भवति, वस्त्राणि परिवर्तनीयानि भवन्ति, यत्र वयं तिष्ठामः तत्र सर्वदा अस्माभिः स्वच्छता करणीया भवति। तथा च अस्माकम् अन्तःकरणं वयं चिन्तयामः वयं तु पवित्राः एव जाताः, तथा नास्ति, तत्रापि मालिन्यं प्रविशति एव, बहुविध विकाराः उत्पन्नाः भवन्ति एव, तस्मात् तत्र शुचित्वं वयं पश्यामः। दुःखं, दुःखेषु सुख ख्याति भवति, यत् दुःखदायकम् अस्ति तत्र वयं सुखम् अन्वेषयन्तः भवामः, तत्र एव सुखम् अस्ति, तत्र एव सुखम् अस्ति, तस्या पृष्ठतः वयं धावन्तः भवामः। तो दुःख विषयेषु सुखस्य प्रतीति, सुखस्य ख्यातिः अस्ति। अनात्मसु आत्मख्याति, अनात्मसु यत् अनात्मम् अस्ति तत्र वयम् आत्मख्यातिं पश्यामः। एतत् शरीरम् अनात्मा अस्ति, परन्तु अत्र वयम् आत्मख्यातिं पश्यामः। अस्माकम् इन्द्रियाणि सन्ति, तानि तु प्रकृतेः विकाराः विकाररूपेण सन्ति, परन्तु वयं तत्र आत्मख्यातिं कुर्मः। एवं वदति अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्याति अविद्या। एषा अविद्या अस्ति। अस्मिता का अस्ति? दिग्दर्शन शक्तयोरेकात्मता एव अस्मिता। अस्मिता अस्ति यत् दृक् शक्ति अस्ति, दर्शन शक्ति अस्ति, आत्मता एव अस्मिता अस्ति। दृक् शक्ति तो अस्माकं द्रष्टा यः अस्ति जीवः, दर्शन शक्ति इंद्रियाणि सन्ति, अस्माकं मनः अस्ति, अस्माकं एकात्मता एव भवति। तत्र अस्माकं मनः पृथक् अस्ति, अहं पृथक् अस्मि इति भावना न भवति, तस्य एकात्मता एव भवति, अस्मिता भवति, तस्याः नाम अस्मिता। अनन्तरं सुखं, रागः, सुखानुशयी रागः, सुखस्य अनुसरणं करोति तादृशः भावः अस्ति रागः। यत्र वयं सुखं
प्राप्नुमः तत्सुखं वयं पुनः पुनेन प्राप्तुम् इच्छामः, तत्र पुनः अस्माकम् इच्छा भवति एतत् सुखं पुनः भवतु अस्माकं। तस्य पुनः पुण्येन या प्राप्ति इच्छा अस्ति तस्य नाम रागः, तदा रागः भवति। दुःखानुशयी द्वेषः, दुःखस्य यदा अस्माकं पुनः स्मरणं भवति तदा वयं द्वेषं कुर्मः, तत् न भवेत् इति वयं दूरीं स्थापयितुम् इच्छामः, अथवा अस्माकं मनसि तद्विषयकं कोपः भवति, तद्विषयकम् असहना भवति, तस्य नाम द्वेषः। अग्रिमे अभिनिवेशः वदति, स्वरसवाही विदुषोऽपि तथारूढो अभिनिवेशः। अभिनिवेशः अस्ति अहं सर्वदा भवेयम्, एतादृशी स्थितिः न आगच्छेत् यदा अहं न भवेयम्, एतादृशः अभिनिवेशः। यस्यां स्थितौ जनः भवति स तस्यां स्थितौ सर्वदा स्थातुम् इच्छति। किंचित एक आङ्ग्लशब्दः भवति कंफर्ट जोन, तत्रैव स्थातुम् इच्छामः वयं, यस्मिन् संघटनस्य वर्तुले वयं स्मः वयं तत्रैव स्थातुम् इच्छामः। कतिचन लाभाः तत्र सन्ति। यस्मिन् समाजे वयं स्मः वयं तत्रैव तस्मिन् वर्तुले स्थातुम् इच्छामः। कस्मात्? तत्र कतिचन अस्माकं कृते सौविध्यानि सन्ति। यत्र यस्मिन् निवेशने वयं भवामः तत्रैव स्थातुम् इच्छामः। कतिचन सौविध्यानि सन्ति, तत्र वयम् अभ्यस्ता जाता। तथैव अस्मिन् शरीरे अपि वयम् अभ्यस्ता जाता, सूक्ष्म शरीरे अभ्यस्ता जाता। तस्मात् इतः बहिः गन्तव्यमस्ति इति चिन्तनं न भवति। अहं सर्वदा स्थातुम् इच्छामि। नाम मृत्युभय रूप यः क्लेशः अस्ति सः तु अभिनिवेशः। स वदति विदुषः अपि तथारूढः, यः विद्वान् अस्ति तस्मिन् अपि तथैव भवति एषः क्लेशः। सः अपि तत् त्यक्तुं न इच्छति, न तत्र तस्य भावः न भवति। तथा च स्वरसवाही अस्ति, कश्चित् अन्यः एतस्य उत्पादनं न करोति, बहिर्भागतः एषः क्लेशः अस्मासु न प्रविशति। यथा रागः अस्ति तर्हि सुखं प्राप्नुमः, तस्य पुनः पुनः इच्छां कुर्मः, रागः एवं बहिर्भागतः आगतः। दुःखमपि अन्येषां माध्यमेन वा बहिर्भागतः वा प्राप्तवन्तः, तर्हि तस्य अनुशयं करोति, तादृशः क्लेशः द्वेषः। परन्तु एषः अभिनिवेशः स्वरसवाही अस्ति, स्वयमेव उत्पन्नः अस्ति। अस्माकम् आरम्भकालतः अनादि इति वक्तुं शक्नुमः। कल्पस्य आरम्भतः यदा आरभ्य अस्माकं जन्म अस्ति तदा आरभ्य अस्माभिः सह एषः अभिनिवेशरूप क्लेशः निरन्तररूपेण स्थिता अस्ति। एवं पञ्च क्लेशाः उक्ताः। अविद्या अस्ति एतेषां क्षेत्रम्। अविद्या कारणतः एते दृढा भवन्ति, उत्पन्ना भवन्ति, एतेषां दृढता भवति। तदवति ते प्रतिप्रसव हेयाः सूक्ष्माः। कथं? यदा क्रियायोगानाम् अभ्यासः कृतः तदा एते क्लेशाः सूक्ष्माः जाताः, सूक्ष्माः भवन्ति। क्रियायोगस्य अभ्यासेन सूक्ष्माः ते क्लेशाः प्रतिप्रसव हेयाः। हेयः दूरीकरणीया। दूरीकरणीया नाम कथं दूरीकरणीया? ते प्रतिप्रसवः। प्रतिप्रसव नाम प्रसवं नाम यथा उत्पत्ति भवति, प्रसवः भवति, तर्हि बहिः आगच्छन्ति, जन्म भवति, तदा पुनः तत्रैव प्रेषणीया, नाम तेषां प्रतिप्रसवः करणीयः अस्ति। तादृश वदति प्रतिप्रसव। प्रतिप्रसव नाम कुतः उत्पन्ना सन्ति? अविद्यातः उत्पन्ना सन्ति। तर्हि अविद्या कुतः उत्पन्ना अस्ति? अज्ञानतः उत्पन्ना अस्ति। तस्मात् एतेषां तत्रैव प्रेषणम्। अविद्या यदा समाप्ति भवति तदा एतेषां समाप्ति भवति। अविद्या कदा समाप्ता भवति? यदा ज्ञानस्य उदयः भवति। एवं क्लेशानां विषये उक्तम्। एते तु तथा ध्यान हेयास्तद्वृत्तयः। यदा क्रियायोगस्य अभ्यासं कुर्मः वयं,
तदा एते क्लेशा स्थूल रूपेण तु न भवन्ति, एते सूक्ष्माः भवन्ति, परन्तु एतेषां वृत्तयः अस्माकं चित्ते तु तिष्ठन्ति एव। यदा अवसरः भवति, यदा आनुकूल्यं प्राप्नुवन्ति, तदा पुनः ते स्थूला नाम अभिभूत तत्र प्रवृत्ताः भवन्ति। तस्मात् ध्यानहेयाः वृत्तयः, एतेषां वृत्तयः तु ध्यानेन दूरीकरणीयाः, ध्यानहेयास्तद्वृत्तयः। अग्रे कश्चित् विषयः उक्तः अस्ति। कर्माशयः अस्ति, यत् कर्माणि सन्ति, कर्मणाम यः विपाकः अस्ति, तस्य वासनाः या सन्ति अस्माकं चित्ते, तस्य नाम कर्माशयः। सः कर्माशय एव क्लेशस्य मूलमस्ति। यदा कर्माणि तत्र कर्माशयः अस्ति, स एव क्लेशस्य मूलः अस्ति। कथमस्ति? दृष्ट अदृष्ट जन्म वेदनीयः, दृष्ट जन्म वेदनीय, अदृष्ट जन्म वेदनीय। कतिचन कर्माणि सन्ति, तेषां फलं तु दृष्ट जन्मनि नाम अस्मिन् जन्मनि एव भवति। कतिचन कर्माणि सन्ति, तेषां फलं तु अन्तर्जन्मसु भविष्यति। अदृष्ट जन्म वेदनीया सन्ति ते क्लेशात्। तदा एवं दृष्ट वेदनीया अदृष्ट जन्म वेदनीया च एते सन्ति। सति मूले तद्विपाको जाति आयुर्भोगः। यावत्पर्यन्तं मूलम् अस्ति, कर्माशय अस्ति, तावत्पर्यन्तम् एतेषां विपाकः भवति। केन रूपेण? जाति रूपेण, आयु रूपेण, भोग रूपेण। जाति आयु भोग। जाति नाम ब्राह्मण क्षत्रिय इत्यादि जाति नास्ति, जाति नाम जन्म। तावत्पर्यन्तं पुनः पुनः जन्म भवति, यावत्पर्यन्तं कर्माशय अस्ति। सति मूले, मूले सति कर्माशये सति, कर्माशये यावत्पर्यन्तम् अस्ति अस्माकं, तावत्पर्यन्तं तस्य विपाकः भविष्यति एव। कदाचित् केषाञ्चित् कर्मणाम् अस्मिन् जन्मनि, केषाञ्चित् कर्मणाम् अनन्तरजन्मसु। तो तेषां फलं विपाकः कथं भवति? जाति रूपेण भवति, आयु रूपेण भवति, भोग रूपेण भवति। जाति नाम जन्म भवति, भिन्न भिन्न जन्मानि भवन्ति। तस्मात् जाति रूपेण, आयु रूपेण यस्मिन् जन्मनि वयं प्राप्तवन्तः जन्म, तस्य एक निश्चित आयुः अस्ति। तर्हि तावत् पर्यन्तं ते भोगाः सन्ति। अनन्तरं भोगाः तस्मिन् जन्मनि ते भोगाः सन्ति। भोगाः तस्मात् कर्माणि सन्ति, तेषां भोगः करणीयः अस्ति अस्माभिः। तस्मात् वदति तद्विपाकः जाति आयु भोगः। ते भोगाः कीदृशाः सन्ति? ते फलाद् परिताप फलाः, पुण्य पुण्य हेतुत्वात्। यतोहि कर्माणि तु द्विविधानि सन्ति, पुण्यकर्माणि अपुण्यकर्माणि। तेषाम् अपि कर्माशय अस्ति, तस्य फलमपि तादृशमेव अस्ति। पुण्यकर्मणां फलमस्ति ह्लादः। तदा ये भोगाः सन्ति ते ह्लाददायकाः सन्ति। अपुण्यकर्मणां भोगः अस्ति परिताप फल। परिताप भवति, तेषां कारणतः दुःखं भवति। एतादृशा ये जाति आयु भोगाः सन्ति, ते पुण्य अपुण्य कर्मणां कारणतः हलात् फला परिताप फलाः च सन्ति। एवं वदति परिणाम ताप संस्कार दुःखैर गुण वृत्ति विरोधाच दुःखमेव सर्वं विवेकिनः। तो यदा एते हम पुण्य अपुण्य रूप फलानां प्राप्ति भवति, तदा ह्लादः भवति, परितापः च भवति। तो
हलात् परितापः भवति, हलादः भवति तर्हि तु प्रसन्नता अस्ति, आनन्दः अस्ति। हलात् फल परिताप फल तदा दुःखम् अस्ति, तर्हि दुःखम् अस्ति तत्तु अस्ति एव दुःखम्। परन्तु विवेकिनः कृते, यः विवेकशीलः अस्ति, यस्य विवेकः जागृतः अस्ति, तादृशस्य कृते तु सर्वं दुःखमेव अस्ति। यत् लादफलमपि तदपि दुःखकारकं, सः एवं चिन्तयति। कथं चिन्तयति? तदा वदति परिणाम दुःखम्। फलाद् परिणामः येषाम् अस्ति तत्रापि सः परिणाम दुःखं पश्यति। परिणाम दुःखं नाम यदा सः सुखं पश्यति, अनुभवति, फलादम् अनुभवति, तदा अनन्तरं यदि विवेकेन सह विचारं करोति तदा तस्य अनन्तरकाले तु परितापः भवति। अहो एतत् इदानीम् एतस्य तु समाप्ति जाता, एतत् सुखम् आसीत्, सुखं तु समाप्तं भविष्यति, अथवा तस्य अन्यविध कष्टानि भवन्ति। इदानीं बहु उत्तमम् अस्ति, मम उपभोग सामर्थ्यमेव नास्ति, इदानीं शरीरम् इदानीं जर्जरं जातं, सर्वं तु अस्ति मम पार्श्वे, परन्तु इदानीं तथा परिणाम दुःखम् अस्ति। द्वितीयम् अस्ति ताप दुःखम्। ताप दुःखं भोगाः तु समाप्ता भवन्ति, तेषां विनाशः भवति, विनाशशीलाः सन्ति। विनाशशीलाः सन्ति, यदा विनाशः तापः भवति, संतापः भवति। ओ पूर्वम् एवम् आसीत्, इदानीम् एतत् अस्ति, इदानीं समाप्तं जातम्, इदानीं मम शरीरस्य स्थितिः एव तादृशी नास्ति, एवं तापः भवति। तथा संस्कार दुःखं, यदा भोगानाम् उपभोगकालः भवति तस्मिन् समये कर्माणि कुर्मः, उत्तमानि अनुत्तमानि, तेषां कश्चित् संस्कारः अस्ति, पुनः कर्माशयः संगृहीतः भवति, तस्मात् संस्कार दुःखम्। एवं भोगाः ये सन्ति, लादफलाः अपि सन्ति, ते अपि परिणाम दुःखकारकाः, ताप दुःखकारकाः, संस्कार दुःखकारकाः सन्ति भोगाः। अन्यच्च विवेकी अन्यतपि एकं चिन्तनं करोति। सः किं चिन्तनं करोति? गुणवृत्ति विरोधात्। गुणानां परस्परं वृत्ति विरोधः अस्ति। कथमस्ति? सत्त्वगुणस्य स्वभावः तु प्रकाशात्मकः अस्ति, तमोगुणस्य पूर्णतया जाड्योत्पादकः अस्ति, तस्मात् द्वयोः मध्ये विरोधः अस्ति। एकस्य स्वभावः स्थितिशीलः अस्ति, तमोगुणस्य रजोगुणस्य गतिशीलः अस्ति, क्रियाशीलः अस्ति। सत्त्वं सदा प्रकाशे निमग्नं भवति, तमः तु तत्र मोहे निमग्नः भवति। एवं एतेषां गुणवृत्तीनां विरोधः अस्ति। सर्वदा एकः एव गुणः न तिष्ठति, एतेषां वृत्तयः यदा भवन्ति तदा स्वस्वप्रभावं दर्शयन्ति। तस्मात् वदति परिणाम ताप संस्कार दुःखैर्गुणवृत्ति विरोधाच्च सर्वं विवेकिनः कृते दुःखमेव अस्ति। वस्तुतः दर्शन शास्त्राणि सर्वत्र लोके यानि सन्ति तत्र चतुर्विध चिन्तनं सार्वत्रिकम् अस्ति। दर्शन शास्त्रस्य विषयः एषः एव अस्ति। एकं तु अस्ति हेयम्। हेयं किम् अस्ति? यत् दुःखम् अस्ति, अनागतं दुःखम्, दुःखं तु हेयमस्ति, दूरीकरणीयमस्ति। हेयं किं निमित्तं दर्शनं? तदा तत्र अस्ति चत्वारि प्रयोजनानि। तथा हेयमस्ति। द्वितीयमस्ति हेयस्य हेतु, तस्य कारणं किमस्ति? यत् हेयमस्ति, दूरीकरणीयमस्ति, तस्य कारणं किमस्ति? द्वितीयमस्ति। तृतीयमस्ति हानं। हानं नाम तस्य उपस्थिति कस्मात् अस्ति? यत् हेयमस्ति तस्य कारणं किम् अस्ति? करणीयमस्ति। हानं नाम किं दूरीकरणीयमस्ति? और हानोपाय, तस्य दूरीकरणस्य उपायः कः अस्ति? एवं वदति हेयं
हेय हेतु हानम हानोपायः। सर्वत्र दर्शनशास्त्रेषु एषः विषयः अस्ति। तस्याधारेण ते अपि स्वस्व विषयं वदन्ति। यथा बौद्ध दर्शने चत्वारि आर्य सत्यानि सन्ति। प्रथमम् आर्य सत्यं दुःखं, दुःखम् अस्ति। द्वितीयम् आर्य सत्यं समुदयः, दुःखस्य कारणं सांसारिक विषयेषु तृष्णा अस्ति। तृतीयं तस्य निरोधः, दुःखस्य निरोधः अस्ति, तस्य अस्तित्वम् अस्ति, दुःखं दूरं कर्तुं शक्यते। तो दुःख निवारणस्य उपायः अस्ति इति वदति बौद्धदर्शनं। मार्गः, तस्य मार्गः अपि अस्ति, अष्टाङ्गिकयोगः इति। बौद्धदर्शने आर्यसत्यानि चत्वारि, तेषाम् अस्तित्वम् अस्ति। आर्यसत्यं दुःखम् अस्ति, दुःखस्य समुदयः अस्ति, दुःखस्य कारणम् अस्ति, निरोधः, तस्य निरोधस्य उपायाः सन्ति, तथा च मार्गः अस्ति, तन्निमित्तं प्रक्रिया काचित् अस्ति। तथैव योगदर्शनमपि वदति दुःखं दूरीकरणीयम् अस्ति। हेयं हेयम् अनागतं दुःखं, हेयं दुःखम् अनागतं। किमर्थम् अनागतं दुःखं? केवलं दुःखं किमर्थं न उक्तं? तदा यत् दुःखं भूतकाले अनुभूतं तत्तु अनुभूतं, तस्य तु समाप्तिः जाता। इदानीं पुनः तस्य अस्तित्वं नास्ति। वर्तमान काले वयं यत्र स्मः तत्र सुखं वा दुःखं वा तत् सर्वं तु भोक्तव्यमेव, तत् प्रक्रियायाम् अस्ति, इदानीं तस्य समाप्तिः नास्ति। तस्मात् अनागतं दुःखं यत् न आगतम् अस्ति इदानीं पर्यन्तं, तादृशं दुःखं हेयं, दूरीकरणीयम्। दुःखस्य कारणं किमस्ति तद्वदति। दुःखस्य कारणमस्ति, यत्किमपि दुःखं तस्य कारणमस्ति। योगदर्शनं वदति तस्य कारणम् अविद्या अस्ति। अविद्या अस्ति, अविद्या कारणतः वयं किं पश्यामः, कीदृशी अनुभूतिः भवति? तदा द्रष्टा दृश्यम् एतयोः संयोगाः प्रतीयते। अविद्या कारणतः, अविद्या कारणतः द्रष्टा दृश्यं च एतयोः संयोगः अनुभूयते। आत्मा जीवः जीवात्मा चित्तेन सह ऐक्यम् अनुभवति, दृश्येन सह ऐक्यम् अनुभवति। एषः संयोगः अस्ति। अविद्या कारणतः एषः संयोगः भवति। यदा अविद्या दूरी भवति तर्हि एषः संयोग भावना नष्टा भवति, तदा संयोगः नष्टः। हानं नाम एतस्य उपायः कः अस्ति? यत् हेयमस्ति, यत् दूरीकरणीयमस्ति, तस्य कारणम् उक्तम्। इदानीं तत् दूरीकर्तुं तस्य कथं दूरीकरणीयं? संयोगाभावेन दूरीकरणीयमस्ति। तर्हि तस्य प्रक्रिया का अस्ति? तद्वति विवेकख्याति हानोपायः। एवं उक्तमस्ति यदा विवेकख्याति भवति तदा अविद्यायाः नाशः भवति, तेन संयोग अभावः भवति। संयोगः न भवति, संयोगस्य अभावः। संयोगः पूर्वमपि नास्ति, अविद्या कारणतः वयम् अनुभवामः यत् संयोगः अस्ति। यदा अविद्या समाप्ता भवति, अविद्यायाः अभावः भवति, तर्हि संयोगस्य अभावः स्वयमेव भवति। संयोगस्य अभावः यदा भवति तदा हेयं किमपि अवशिष्टं न भवति, तदा दृश्ये कैवल्यं तदस्ति। सूत्ररूपेणापि एते विषया अग्रे पुनः उक्ताः सन्ति। हेयं दुःखम् अनागतं, यत् अनागतं दुःखं, न आगतं यत् दुःखं तत् अनागतं दुःखं हेयं, दूरीकरणीयम्। तस्य कारणं किं? हेय हेतु किमस्ति? दृष्टि दृश्ययोः संयोगः हेय हेतुः। एकवारं किञ्चित् पुनः वयं
पूर्वं चित्रं पश्यामः। अत्र संयोगः कयोः अस्ति, द्रष्टुः दृश्यस्य च। इदानीं दृश्यस्य विषये अग्रे वर्णनं करोति। दृश्यं नाम किम् अस्ति, दृश्यं कीदृशम् अस्ति। यदि यावत् पर्यन्तं तस्य विषये स्पष्टता न भविष्यति तावत् पर्यन्तं संयोगस्य अभावः न भविष्यति। तस्मात् दृश्यस्य विषये अपि पुनः उक्तमस्ति। दृश्यं किम्? एवं तदा दृश्यं दृश्यं वदति प्रकाश क्रिया स्थितिशीलः भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यं। दृश्यस्य शीलं किम् अस्ति? यत्किमपि दृश्यम् अस्ति, संसारः अस्ति, अस्माकं भूतेन्द्रियात्मकं यत्किमपि अस्तित्वम् अस्ति तत् सर्वं दृश्यकोटौ अस्ति। पुरुषात् बहिः यत्किमपि अस्ति तत् सर्वं दृश्यम्। दृश्यं नाम इन्द्रियाणां माध्यमेन वयम् अनुभवं कुर्मः, केवलं तावत् नास्ति दृश्यम्, अस्माकम् अस्तित्व सहितं दृश्यम् अस्ति। तदा एतस्य शीलम् उक्तमस्ति। कीदृशं शीलम् अस्ति दृश्यस्य? प्रकाशः क्रिया स्थितिः, एतत् एतस्य शीलम् अस्ति। कस्मात् अस्ति? वर्तमान समये भौतिकवादिनः सन्ति, ये तो नास्तिकः वा मेटीरियलिस्टिक् वा अनीश्वरवादिनः वा, तेषां चिन्तनं तु केवलं द्वयोः तत्त्वयोः अस्ति। कथं द्वयोः तत्त्वयोः अस्ति? एकं तु ते वदन्ति मैटर अस्ति, तस्य स्थितिः अस्ति, तथा च द्वितीयं वदन्ति तस्य गतिः अस्ति। तो स्थिति गति मध्येव तेषां सम्पूर्णं तन्त्रं दर्शनस्य स्थितम् अस्ति। तो परन्तु भारतीयं दर्शनं वदति एतत् त्रिक् अस्ति, स्थितिः अस्ति, गतिः अस्ति, प्रकाशः अस्ति। संपूर्णम् अस्तित्वं यत्किमपि अस्ति तत्र एते त्रयः अपि सन्ति एव। त्रयः गुणाः सन्ति। एतेषां धर्मः एतादृशः अस्ति। सत्त्वगुणः प्रकाशकः अस्ति, रजोगुणः क्रियाशीलः अस्ति, क्रियात्मकः अस्ति, तमोगुणः स्थितिशीलः अस्ति। तस्मात् सर्वत्र एते त्रयः गुणाः सन्ति एव। एतादृशः शीलः अस्ति एतस्य दृश्यस्य। स्थितिः अस्ति, क्रिया अस्ति, प्रकाशः अस्ति। यत्किमपि वयं लोके पश्यामः अथवा यत्किमपि अस्माकं दृष्टौ नापि आगच्छति तत्रापि एते त्रयः गुणाः सन्ति, प्रकाश क्रिया स्थिति। एकमेतत् उक्तं। द्वितीयं भूतेन्द्रियात्मकम् अस्ति। एतस्य स्थितिः कीदृशी अस्ति? भूतात्मकम् अस्ति। एतत् पञ्चभूतानि सन्ति। पञ्चभूतानां जगत् अस्ति पाञ्चभौतिकं। पाञ्चभौतिकं पृथ्वीलोके वयं पाञ्चभौतिकजगति निवसामः, तस्मात् भूतात्मकम् अस्ति। द्वितीयमस्ति इन्द्रियात्मकं। वयम् अनुभवं कुर्मः इन्द्रियाणां माध्यमेन तथा च मनसा। पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि, मनः एवं एकादश करणानि सन्ति, उपकरणानि सन्ति अनुभव निमित्तं। भूतात्मकं जगतः अनुभवं वयम् इन्द्रियाणां माध्यमेन कुर्मः, तस्मात् भूतेन्द्रियात्मकम् अस्ति एतत् सर्वं दृश्यम्। अथ च एतस्य उद्देश्यं किमस्ति?
भोगः अपवर्गः। यावत् पर्यन्तम द्रष्टा जीवात्मा भोगे मग्न अस्ति तावत् पर्यन्तम दृश्यं तस्य कृते भोगानाम् उपलब्धतां करोति। यदा तस्य विवेक ख्याति भवति ज्ञानोदय भवति तदा भोगाः पार्श्वे भवन्ति। तदा इतः एव तस्य अपवर्ग निमित्तम अग्रे मार्गः प्रशस्तः भवति। तस्मात् दृश्यम् एव भोगान् अपि प्रददाति अपवर्ग मार्गे अपि प्रेरयति। एवं उक्तम् दृश्यस्य शीलं प्रकाशः क्रिया स्थिति। एतस्य आत्मा भूतानि इंद्रियाणि नाम अस्तित्वं भूतात्मकम् इंद्रियात्मकम् तथा च एतस्य उद्देश्यं भोगः अपवर्गः च। एतत् सूत्रम् एकवारं पुनः वदामि। प्रकाश क्रिया स्थितिशीलः भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम्। अग्रे चलामः। एतत्तु दृश्यम् उक्तम्। अग्रे गुणस्य विषये उक्तं। गुणा नाम तत्र पूर्वसूत्रे उल्लेखः आगतः प्रकाश क्रिया स्थितिशीलम्। इदानीं दृश्यस्य भेदाः सन्ति। कीदृशाः भेदाः सन्ति? तथा चत्वारो भेदाः एतस्य उक्ताः सन्ति। तदा विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि यथा इक्षुदण्डः भवति तस्य पर्वाणि सन्ति। एकः पर्व द्वितीय पर्व तृतीय पर्व चतुर्थ पर्व। तथैव एतस्य दृश्यस्यापि चत्वारि पर्वाणि सन्ति। कथम्? एकस्तु विशेषपर्वः। विशेषः नाम ये तो वयं स्थूल महाभूतानि पश्यामः तस्य नाम विशेषः। आकाशः वायु अग्नि आप पृथ्वी इति अधा अधा यत् रक्तवर्णीय चतुरस्रे एतानि पंच महाभूतानि दर्शितानि सन्ति। तो एतत् सर्वं तु विशेषः। द्वितीयम् अविशेषः। अविशेषः पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि मनः पंच तन्मात्राणि तथा च अहंकारः एवं अविशेषः इति सन्ति। सांख्यशास्त्रे अपि वयम् अभ्यसितवन्तः। अविशेषः एकस्मिन् तत्र दीर्घमण्डलाकारे तत्र त्रिनाभिचक्रे एतस्य कृते विशिष्टः शब्दः कश्चित् अस्ति। त्रिनाभिचक्रं। त्रिनाभिचक्रं कस्मात् अस्ति? एतस्य त्रिनाभि इति कल्पना गणित भाषायां वदन्ति। एतस्य तो फोकस एकं न भवति, फोसाई केन्द्रद्वयं भवति। केन्द्रद्वयं तथा च एकम् एतस्य मध्यगात्रिज्या भवति। एवं तस्मात् त्रिनाभिचक्रम् एतस्य विशिष्ट नाम उक्तमस्ति वेदेषु। भवतु तर्हि एतादृशे त्रिनाभिचक्रे यत्र नीलवर्णीय आवृत्ति अस्ति परिधि अस्ति तत्र एते सर्वे आगताः सन्ति। एते तु अविशेष रूपेण गणिताः सन्ति। तर्हि विशेषः अविशेषः अनन्तरं महत् यत् अस्ति प्रकृतेः प्रथमः विकारः महत् इति अस्ति। तावत् पर्यन्तम् अहङ्कारस्य उत्पत्तिः न जाता, चलनं तु आरब्धम्। तत्र किञ्चित् विचलनम् अभवत्। तस्मात् तत्र महत् अस्ति। तत्तु लिङ्गमात्रम् अस्ति। लिङ्गमात्रं तत्र प्रकृति तु अलिङ्गम् अस्ति परन्तु अत्र लिङ्गमात्रता आगता। परन्तु अहङ्कार वृत्ति न जाता, त्रिविध अहङ्काराः न उत्पन्ना परन्तु लिङ्गमात्रं तस्य लय भवति। कुत्र? प्रकृतौ। तथा च अलिङ्गम्। अलिङ्गम् अस्ति प्रकृति, तत्र किमपि चिह्नं नास्ति तस्य। तस्मात् अलिङ्गम्। अथवा तस्य कुत्रचित् अपि लय न भवति। महतः तु प्रकृतौ लयं भवति तस्मात् लिङ्गं तत् अस्ति। प्रकृतेः कुत्रचित् अपि लय न भवति, मूल प्रकृति तिष्ठति। एवं चत्वारि पर्वाणि सन्ति।
गुणानां प्रथमः तु विशेषः, द्वितीय अविशेषः, तृतीय लिंगमात्रं, चतुर्थ पर्वः अलिंगम् एवं गुणपर्वाणि सन्ति। अनन्तरं समीचीनम्, एतत् सर्वं तु दृश्यस्य विषये वयं दृष्टवन्तः। एवं तथा अविद्याकारणतः संयोगः भासते, तत्र कयो संयोगः? द्रष्टुः दृश्यस्य च। दृश्यस्य विषये वयं दृष्टवन्तः यत् तस्य शीलमस्ति, प्रकाशक्रियास्थितिः, तस्य तु आत्मकता अस्ति, तस्य अस्तित्वमस्ति, भूतात्मकम् इन्द्रियात्मकं, तस्य उद्देश्यमस्ति भोगः अपवर्गः। तथा च एतत् सर्वं तु गुणस्य एव पर्वाणि सन्ति, चतुर्विधानि एतत् दृश्यस्य स्वरूपमस्ति। तथा द्रष्टा कीदृशः अस्ति? सः तु दृशिमात्रः, शुद्धोऽपि प्रत्ययानुपश्यः। दृशिमात्रः सः द्रष्टा अस्ति, सः तु शुद्धः अस्ति, तथापि प्रत्यय अनुपश्यः अस्ति। सः चित्त मध्ये यादृशः प्रत्ययः भवति, ज्ञानस्य यादृशः आभासः तत्र उत्पन्नः भवति, तेन सः अपश्यति, तत्र सः आत्मानमपि पश्यति, तत्र सः आत्मीय भावमपि पश्यति, तेन अनुपश्यः, तेन पश्यति सः, तादृशः तु द्रष्टः। तदर्थ एव दृश्यस्य आत्मा, तस्य कृते एव तन्निमित्तम् एव दृश्यस्य आत्मा अस्ति। दृश्यस्य अस्तित्वं द्रष्टुः कृते एव अस्ति। अनन्तरम् अस्ति कृतार्थं प्रति नष्टम् अपि अनष्टं तदन्यसाधारणत्वात्। यदा यदा द्रष्टा कृतार्थः भवति, सः एतत् सर्वं जानाति, ज्ञानोदयः भवति, तदा सः कृतार्थः भवति। तर्हि तं प्रति तु दृश्यं नष्टं भवति। इदानीं तस्य कृते दृश्यस्य किमपि प्रयोजनमेव नास्ति। परन्तु अन्यसाधारणत्वात्, इन जनरल भवति, सामान्य जनानां कृते, अन्येषां कृते तु तस्य अस्तित्वम् अस्ति एव, तस्मात् सर्वेषां कृते नष्टं न भवति। यः कृतार्थः अस्ति सः दृश्यस्य इदानीं तस्य प्रयोजनं नास्ति, तर्हि नष्टवत् एव अस्ति। एवं अग्रे स्वस्वामी शक्तयोः स्वरूपोपलब्धि हेतु संयोगः, संयोगः अस्ति, तस्य तत्र उद्देश्यं किम् अस्ति, संयोगः किमर्थं भवति? तदवति दृश्यस्य शक्ति तथा च तस्य स्वामिनः शक्ति उपलब्धा भवेत्, तस्य स्वरूपस्य उपलब्धि भवतु, तन्निमित्तमेव संयोगः भवति। तस्य हेतु अविद्या अस्ति, संयोगस्य हेतु अविद्या अस्ति, अविद्या कारणतः एव सः संयोगः भवति। परन्तु तस्यापि किञ्चित् प्रयोजनम् अस्ति। यदा अविद्यायाः अभावः भवति तदा संयोगस्य अभावः भवति, तदा कैवल्यं भवति। अद्य एतावदेव, एतावान् समयवत् अद्य अत्रैव विरामं स्वीकुर्मः, श्वः पुनः अग्रे सरामः। सर्वेभ्यः नमो नमः। प्रकाश महोदय शृणोति?